Not yet. Give us a minute. Okay, Amma. How to get the view options? What view? Fit to window? What, Ma? Parama? Yeah. ಹಲೋ, ಕೇಳ್ತಾ ಇದ್ದಾ? Yeah. ನಾನ್ ಮಾತಾಡೋದು ಕೇಳ್ತಾ ಇದ್ದಾನೆ? Yes. ಓಕೆ, ಸ್ಟಾರ್ಟ್ ಮಾಡೋಣ. Yeah. I think Houston, are you guys ready? Battala. Yeah, we're ready. Okay. All right. Actually, you come. Yeah. Vaisha, go on. Start. What? Yes, starting. Start. Om Shuklambaradharam Vishnum Shashivarnam Chaturбhujam Prasannavadhanam Dhyayet Sarvavignopashante Tasya Sthirabhadraadhya Parishadya Parashtatam Vignam Nignanti Satatam Vishwaksenam Tamashaye Vyasam Vasishtharam Shakte Pautamakanmasham Parasharatmajam Vande Shukatatam Taponidhim Vyasaya Vishnurupaya Vyasaya Vishnave Namo Vai Brahmanitaye Vasishtaya Namo Namaha Avikaraya Chittaya Nityaya Paramatmane Sadaikarupa Rupaya Vishnave Sarvajishnave Yasya Smarana Matrena Janma Samsara Bandhanat Vimuchyate Namastasmai Vishnave Prabhavishnave Om Namo Vishnave Prabhavishnave Vaitampayana Uvacha Sutta Dharma Vishena Pavanani Sarvashaha Yudhishthirasnanavam Punarevadhyabhashataha Yudhishthira Uvacha Mekam Daivatam Lokam Parayanam Suvantakam Kamarchantam Prapnuyatmanava Shubham Otanmasarvadharmanam Bhavatah Paramo Mataha Vimjapan Muchyate Janturjasmashvara Vishnu Uvacha Devanandam Purushottamam Suvannama Tameva Chachayam Purushamavyayam Dhyayan Suvannamasyam Yajamanastameva Cha Anadiniranam Vishnum Sarvalokamaheshwaram Lokadhyaksham Vishnu Sarvaloka Bhavet Brahmanyam Sarvadharmanyam Lokanam Kirtivardhanam Lokanatham Mahadbhutam Sarvabhutabhavam Esha me Sarvadharmanam Bhaktya Pundarikasham Narasada Paramam Yoma Teja Paramam Mahatapa Paramam Brahma Paramam Pavitranam Pavitrayam Devatam Yata Sarvani Bhutani Bhavatya Tasmensya Pranayam Yanti Punareva Yugakshaye Tasya Lokapradhanasya Jagannatya Vishnu Nama Sahasranam Bhavayapaham Jnani Mukani Vishibhipani Tani Vakshami Bhutaye Namnat Sahasraya Vyaso Mahami Chando Nashtadevo भगवान की देवकी सुता
देवकी नंदन विष्णु नामं विष्णु महाविष्णु प्रविष्णुवेनं अनेक रूप दैत्यनाथान् नमामि पुरुषोत्तमम् श्री विष्णु दिव्य सहस्रनाम स्तोत्र नाम से महामंत्र विष्णु परमात्मा श्रीमन्नारायणो देवता शुद्धो भानुरतिबीजं देवकी नन्दनस्पष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्त्रकी चक्रीकीलकम् शार्ङ्गदण्डादगाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगस्सामेति कवचम् आनन्दः परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः विश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविरसत्सैकते मौक्तिकानां मालाधुग्धासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः दुग्धैरधप्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दपुनियादलिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वीरसुरनिलश्चन्द्रसूर्यौ च नेत्रे करुणाभाषाख्योऽपि दहनो यस्य वास्तेयमद्भिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय शान्ताय भुजगशयनं पद्मनाभं श्रेष्ठं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं आदिभूताय भूपते अनेक सपीतवस्त्रं शोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि श्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामां सहितं कृष्णमाश्रये। सहस्रनाम ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत् प्रभुः भूतकृत् भूतभृताहो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषस्साक्षी क्षेत्रज्ञोत्तर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः पौरुषेश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः नारदिनिधनो दाता विदाता दातरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा सविष्टस्तवेरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदद्वनः
प्रभूतस्तिक उद्दामन् पवित्रं मङ्गलं परम् ईशानः प्राणः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरार्दश्य कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेथ प्रजाभवः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु शिश्रवाः अमृतः शाश्वतस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्तः सहिष्णुर्जगदादिजः अनगो विजयो जेत विश्वयोनिर्पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघ शिशूर्जितः अतीन्द्रसङ्ग्रहः सर्गो तथात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधीः अनिर्देशवपुः श्रीमान् अमे आत्मा महादतक विश्वासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्धस्तुरानन्दो गोविन्दो गोविदापतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरु गुरुतमो दामा सत्य सत्य पराक्रमः वाचस्पतिरुदारदिः अग्रनिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा प्रमर्दनः संवर्तको वह्निर्निर्मुदरनीधरः सुप्रसाद प्रसन्नात्मा विश्वभुग्विभुः तत्कर्ता सत्कृतस्साधुर्जयो नारायणः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुषिः सिद्धार्थ सिद्ध संकल्प सिद्धिसाधनः ऋषाहि वृषभो विष्णु वृषपर्वावशोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपस्मै विष्णुप्रकाशनः ओजस्तेजो प्रतापनः पश्चाक्षरो मंत्रस्कंदानुष्कशबिन्दुसुरेश्वरः औषधं जगतस्तेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः कामप्रभो नैकमायो महाशनः विशिष्टशिष्टेष्टशिखण्डिनहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः प्राणदो वासवानुजः पाण्डिनिरधिष्ठान अप्रमर्तप्रतिष्ठितः स्कन्दो वरदो वायुवाहनः वासुदेवो मध्वानो अशोकस्तारुणस्तारशूरशौर्यजनेश्वरः अनुकूलशतावर्तो पद्मनिवेक्षणः पद्मनाभो विन्दाक्ष गर्भशरीरवृद्धो वृद्धात्मा महाक्षगरुडध्वजः चतुरश्रवो भीमस्समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिन्धयः निश्चलो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभनो देवश्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो भुवः व्यवसायो व्यवस्थानः परमस्पष्टपुच्छशुभेक्षणः रामो विरामो विदुषो मार्गो नयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः
वैकुण्ठपुरितप्राणप्राणद प्रणवपृथुः हिरण्यगर्भो व्याप्तो वायुर्दोक्षजः चतुस्सुदर्शनकालपरमेष्टि उग्रसंवत्सरो दक्षो विश्वामो विश्वदक्षिणः तारस्तावरस्तानुष्मान् बीजमव्ययम् अर्धो नर्तो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तविष्टो भूधर्मयो महामकः नक्षत्रनेमिर्नक्षत्री क्षमा समीहनः यज्ञ यज्ञो महेज्येश्च सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुभृतः सुमुखः सूक्ष्म सुघोष सुखदः स्मृत मनोहरो जितक्रोधो वीरबाहुर्विचारणः स्वपानस्तवशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भोदनेश्वरः Padmini, do 51 to 75. धर्मगुप्धर्मकृद्धर्मी सदसच्चरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुसत्तमः विनयो जयः सत्यसन्धो दाशाः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदतिशयोऽन्तकः अजो महार्हः स्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिर्कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रितशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदीः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोचितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्धारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं विशक संन्यासकृच्च मशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदस्तष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः आत्मा विधेयात्मा सच्चित्तिर्चिन्न संशयः बुधिर्नः सर्वतः चक्षुरनीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिः हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सत्पूर्तिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः
भूतवासो वासुदेवः सर्वासुदेवोऽन्यः दर्पः दर्पदं तृप्तो दुर्धरो प्राप्तराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकस्तवक्तव्यं यत्तत्परमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णहेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीलचरत्सरा अमानैमानदो मान्यलोकस्वामी त्रिलोकद्विजः सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो विशोज्योतिधरः सर्वशास्त्रार्थापरः प्रग्रहो निग्रहो विग्रहो निष्कर्षो पराग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्याहुश्चतुर्गतिः चतुरात्मा चतुर्वेदविवेकपान् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गश्चन्द्रनागति इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरश्चन्दो रत्ननाभो सुलोचनः अर्को वाजसनिशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्ता महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यो पावनोन्नतः अमृतांशो मतवो सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुतापनः नेत्रोदोदुम्बरो स्वस्तः शाणूरान्ध्रविशोधनः सहस्राक्षिः सप्तजिह्वः सप्तैरा सप्तवाहनः अमूर्तिरनगोचित्यो भयकृद्भयनाशनः कृतशूरो अधृतः स्वधृतः स्वास्य प्राप्तिं विहाय श्रमणक्षामः सुमर्णोजगोत्तमः धनुर्वेदो दण्डो दमयितागमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राया प्रिया प्रियवर्धनः विहाय सुरुचिर्भुतबुद्धिः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो भोक्ता सुखदो नैकजो ग्रहः अनिर्विण्णः सदामः श्रीलोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिदृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रम शब्दादिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणश्रवणाम्बरः विद्वत्तमो वीतवया पुण्यश्रवणकीर्तनः उत्तारणो स्वप्ननाशनः वीरारक्षणः सन्तो जीवनापर्यवस्थितः अनन्तरूपोऽनन्तः श्रीजितमन्योद्भयापयः चतुरस्रो बलीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूतो लक्ष्मी सुबिरो रुचिराङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः तत्प्रजागरः ऊर्ध्वगः सर्वदाचार्य प्राणद प्रणवपनः प्रमाणं प्राणनिलय प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्तिकारा सविता प्रपितामहः यज्ञो यज्ञपति यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञधृत्यज्ञी यज्ञसाधनः यज्ञान्तकृत्य अन्नमन्नाद एव च
आत्मयोनिः स्वयं जातोर्वैकानः सामगायनः देवकी नन्दनः सृष्टा पापनाशनः शङ्खबिन्नन्दकी चक्री शान्तगन्ध्वादरादरः रणाङ्गपाणिरक्षोभ्यहरणायुधः सर्वप्रहरणायुधो नमैति वनमाली गदी शाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजा भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशप्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवस्य भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्तिः श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे ध्यो स्वचन्द्रार्कनक्षत्राकं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णो व्यासेन कीर्तितं पठेत्यैच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुनो उवाच
पद्मपत्र विशालाक्ष पद्मनाभं सुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो। व्यासोवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतेषु वासुदेव नमोऽस्तुते। श्रीवासुदेव नमोऽस्तुते। ओम् पार्वत्य उवाच तेनो कायेन लघुना विष्णो नाम सहस्रकम् पठ्यते पण्डिते नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम राम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ओम नमः इति। ब्रह्मोवाच नमोऽस्त्वन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। सहस्रकोटि युगधारिणे ओम नमः इति। संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो ध्रुवादितिर्मतिर्मम। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। घोरेषु च व्याधिषु वर्तमानाः संकीर्तनारायणशब्दमात्रं भवन्तु। कायेन वाचा बुद्ध्यात्मना स्वभावात् करोमि यत् सकलं परस्मै नारायणाय समर्पयामि। ओम तत्सत्। Is this Yudhakara Padavashadava? Super. Krishna, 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 Krishna. Padle Narayana. ए लक्ष्मी स्तोत्र ಹೇಳದಾ? ಯಾ ಪದ್ಮಿನಿ ಹೇಳು. नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते। नमस्ते गरुडारूढे सुरभयङ्करी सर्वपापहरे लक्ष्मी नमोस्तुते। देवी नामभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोस्तुते। आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगजे योग संभूते महालक्ष्मी नमोस्तुते। स्थूल सूक्ष्म महारौद्रे महाशक्तिर्महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते। सनस्थिते देवी परब्रह्म स्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोस्तुते। महालक्ष्मी अष्टकस्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनम् विकाले यः पठे नित्यं धनधान्यसमन्वितः त्रिकाले यः पठे नित्यं महाशत्रुविनाशनम्। महालक्ष्मी नित्यं प्रसन्नवरदा शुभा। इंद्रकृत श्री महालक्ष्मी अष्टक स्तोत्रम संपूर्णम्। अच्युताय नमः अनंताय नमः गोविंदाय नमः।
Radhe Krishna. ರಾಧೇ ಕೃಷ್ಣ. ಚಿಗಬ ಹುಷಾರಿದ್ದೀರಾ? ಹಾ ಚೆನ್ನಾಗಿದ್ದೀನಿ. ಕೇಳ್ತಿದ್ಯಾ? ಹಾ ಯಾ ಕೇಳ್ತಾ ಇದೆ. ಹಾ ಏನ ಕೇಳಿಲ್ಲ. ಒಂದ್ ನಿಮಿಷ ಇರಿ. ಏನ್ ಹೇಳು? ರಾಮ್ ಓಕೆ ಒಂದ್ ನಿಮಿಷ. ಎವ್ರಿಬಡಿ ಮ್ಯೂಟ್. ಎವ್ರಿಬಡಿ ಮ್ಯೂಟ್ ಪ್ಲೀಸ್. ಕರೆಕ್ಟಾ? Today's Ajja is in a listening mode. If you want to tell one or two sentences to Ajja, what would it be? So type in the chat to Anushri and Anushri will pass it to us. Okay? Ajja can listen. So he is listening. There are one or two sentences. If you want to tell Ajja, what would it be? So tell it and type it to Anushri and she will share it with us. Guys, pray for Ajja, okay? You can hear what are the two things or one or two sentences you want to tell him. Just tell him and I'm sure he's listening, okay? So each kid, I want you guys to send one or two sentences and Ramama, and between Ramama, me and Aarti Mami will tell it to Ajja Tray. Okay, he can listen. So please, whatever you want to say, send it to Anushri. Okay, Radhe Krishna. Thank you all. Radhe Krishna. Yeah. Thank you. Hi, Rishabh. Hi. Type Rishabh. ಚಿಕ್ಕಪ್ಪ ಹೇಗಿದ್ದೀರಾ? ನೋಡು ಕಾಣ್ತಾ? ಹಾ ಆಗಿಲ್ವಾ? ಶಕ್ತಿ ವಾಪಸ್ ಬಂತ ಅಂತ. ಶಕ್ತಿ ಬಂತು. ವಾಯ್ಸ್ ಸ್ವಲ್ಪ ಕಮ್ಮಿ ಇದೆ. ವಾಯ್ಸ್ ಕಮ್ಮಿ ಇದೆ. ಮಾಸ್ಕ್ ಹಾಕಿದ್ರಿಂದ ಅಂತ. Wait,